Hari Om Namaste. Let us chant Srimad Bhagavad Gita, second chapter, Sankhya Yoga, Shlokas 21 and 22. Veda Vinashinam Nityam Yayena Majamavyayam Katham sa Purushah Partha Kam Ghatayati Hantikam Vasamsi Jirnani Yatha Vihaya नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि वेदा विनाशिनं नित्यं वेदा विनाशिनं नित्यं ययेनमजमव्ययं कथं स पुरुषः पार्थ कथं स पुरुषः पार्थ कं घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि हरिः ओम्।